हरि ओं नमः सर्वेभ्यः। नारिकेलमोदकः। आर्द्रनारिकेलं मिक्सीयन्त्रे पेषयित्वा गुडं कषित्वा उभे सममात्रे गृहीत्वा मिश्रयित्वा कटाहे मन्दाग्नौ पचेत्। किञ्चित् कालानन्तरं सार्द्रं भवति। तदा किञ्चित् घृतं योजयित्वा पुनः अपि हस्तम् अविच्छेद्य चालयेत्। एतावदेव घृतलिप्तायां स्थाल्यां निक्षिप्य शीतलीभूते सति खण्डशः कर्तयेत्। एषा अतीव रुचिकरा अस्ति। अत्यन्तम् आरोग्यकरं स्वादिष्टं च इदं नारिकेलमोदकः। भवान् अपि परीक्षताम्। नमो नमः। सर्वेषां स्वस्तिर्भवतु।